वरदाभय संयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभय संयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभय संयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभय संयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभय संयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभय संयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभय संयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां
रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे।
किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं
अम्बुजं चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं
अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम्
अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं
वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वा कदलीफलद्रोणिकाम्
द्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम्
पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामेतु
दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं
कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां
सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्याश्रियं भजे। वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजञ्चेक्षुशालिं वाकदलीफलद्रोणिकाम् पङ्कजं दक्षवामे तु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजुटां
सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमन्तां मनोहारी रूपां धान्यश्रियं भजे।